ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। तत्र व्याकरणशास्त्रम् अध्यापयामि। भवतां कृते अद्य व्याकरणशास्त्रे वैयाकरणसिद्धान्तकौमुद्यां तिङन्तप्रकरणम् इति भवतां पाठ्यक्रमे वर्तते। तत्र तिङन्तप्रकरणे अयं षष्ठः पाठः भवति, यङ् लुक् नामधातुप्रकरणानि इति। अस्मिन् पाठे भवन्तः यङ् प्रक्रियायाः विषये, यङ् लुङन्तप्रक्रियायाः विषये, नामधातुप्रक्रियायाः विषये च ज्ञास्यन्ति। इतः प्राक्तने पाठे भवद्भिः निज् विषये, सन् विषये च ज्ञातमासीत्। तत्र निच् प्रत्ययः स्वार्थेऽपि विहितः। हेतुमति निच् इति अपरः वर्तते, सः हेतुमद्व्यापारे वाच्ये भवति। अनन्तरं मुण्डमिश्र इत्यादि सूत्रेण प्रातिपदिकेभ्योऽपि विहितः। तत्र प्रक्रिया तावत् समाना, अर्थे एव भेदः। यः स्वार्थे निच् विहितः आसीत् तद्विषये तु भवद्भिः ज्ञातमेव। यत् स्वार्थे विधीयमानः निच् तावन्तमेव अर्थं बोधयति यावान् अर्थः धातोः वर्तते, यथा चोरयति इत्यादौ। हेतुमण् च प्रयोजक व्यापारात् धातोः विधीयते। तत्र यथा पाचयति इत्यादौ पचति इत्यनेन विक्लत्यनुकूलव्यापारः बोध्यते, पाचयति इत्यनेन तु विक्लत्यनुकूलव्यापारानुकूलव्यापारः इति। देवदत्तः विष्णुमित्रेण पाचयति इत्याद्युदाहरणम्। अत्र तावत् देवदत्तनिष्ठः कश्चन व्यापारः, प्रेरणाव्यापारः। सः प्रेरयति विष्णुमित्रं, विष्णुमित्रः पचति। एवञ्च विष्णुमित्रः पचति, देवदत्तः तं प्रेरयित्वा पाचयति। एवञ्च देवदत्तनिष्ठव्यापारः विक्लत्यनुकूलव्यापारानुकूलव्यापारः तद्वाच्ये धातोः निच् भवति हेतुमति च इति सूत्रेण। एवञ्च अत्र तावत् हेतुमति च निच् इति सूत्रेण यः निज्विहितः तत्र कथं प्रक्रिया आसीत्, मध्ये तावत् केचन विशेषाः ते सर्वेपि उक्ताः। यथा अर्तिरि ब्लिरि क्नु ईक्षमायातां पुङ्णौ इत्यादि सूत्रेण धातोः आत्वे कृते पुगागमः विधीयते। एतत् सर्वं ज्ञात्वा भवद्भिः ततः परं सन् प्रकरणविषये पठितमासीत्। सन् प्रकरणे तावत् तदपि द्विविधः सन् भवति। स्वार्थे सन् विधीयते, जुगुप्सते इत्यादौ। तत्रापि धातोः यावानर्थः तावानेव अर्थः बोध्यते सन् प्रत्ययेन। तथा च जुगुप्सते इत्यादौ तदेव भवति। ततः इच्छार्थसन् धातोः कर्मणः समानकर्तृकादिच्छायां वा इति तद्विषयेपि भवद्भिः ज्ञातं। तत्र पिपठिषति, जिगमिषति इत्यादीनि उदाहरणानि। एवञ्च वाग्रहणेन सूत्रे तत्र विकल्पेन वाक्यमपि भवति। यथा पठितुम् इच्छति, गन्तुम् इच्छति। यदा तु वृत्तिः विधीयते तदानीं वृत्तौ पिपठिषति, जिगमिषति इति रूपद्वयम्। अनया रीत्या तत्र सन् विषयेपि भवद्भिः ज्ञातं। ततः कण्ड्वादिभ्यः अपि सन् विधीयते, नामधातुभ्योऽपि सन् विधीयते इत्यादि रीत्या सर्वं पूर्वस्मिन् पाठे अधीतमासीत्। अस्मिन् प्रकरणे तु तस्मिन्नेव क्रमे, नाम ये 12 प्रत्ययाः सन् कच् क्याम्यच् इत्यादयः ये उक्ताः, तत्र निच् प्रत्ययः सन् प्रत्ययश्च उक्तः। ततः परं यङ् प्रत्ययः, यङ् प्रत्ययस्यैव लुगं विधाय यङ् लुगन्त प्रक्रिया अपि आरभ्यते। ततः नामधातुप्रक्रिया इति अस्मिन् पाठे भवन्तः यङ् लुक् नामधातुविषये पठिष्यन्ति। तदित्थं यङ् प्रत्ययः धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रेण पौनः पुण्यं भ्रशार्थश्च क्रियासमभिहारः इति सूच्यते। तस्मिन् द्योत्ये एकाचः हलादेश्च धातोः यङ् प्रत्ययः भवति। एकाच् धातोः यङ् इत्युक्तत्वात् पुनः पुनः जागर्ति इत्यर्थे जाग्रधातोः यङ् प्रत्ययः न भवति। यतोहि जाग्रधातुः न एकाच्। यङ् प्रत्ययस्य आर्धधातुकसंज्ञार्थं धातुग्रहणं कृतम्। आर्धधातुकं शेषः इति सूत्रेण धातोः विहितस्य तिंशित् भिन्नस्य आर्धधातुकसंज्ञा विधानात्।
अन्यथा क्रियासमभिहार इति क्रियावाचिनः एव सम्भवति स च धातुरेव तत एव प्रत्ययोत्पत्तेः स्वतः सिद्धत्वात् धातुग्रहणम् अनर्थकं स्यात्। अनन्तरं नित्यं कौटिल्ये गतौ इति सूत्रं वर्तते। गत्यर्थकेभ्यः धातुभ्यः नित्यं यङ् भवति। गतौ कुटिलतायां द्योत्यायाम्। अत्र नित्यमिति पदात् अयं यङ् प्रत्ययः अस्मिन्नर्थे नित्यमेव प्रयुज्यते। क्रियासमभिहारे यः यङ् विहितः तस्य कदाचित् वाक्यरूपेण प्रयोगोऽपि भवितुम् अर्हति। अनन्तरं लुपसदचरजप भद हद श गुरुभ्यो भावगर्हायाम् इति सूत्रेण धात्वर्थगर्हायां द्योत्यमानायां लुपसदचरजप दह दश गृ इति धातुभ्यः यङ् भवति। एवमेव शुचिसूत्री मूत्री अट्यर्थे शूर्णोतिभ्यः यङ् वाच्यः इति वार्तिकेन अनेकाच् अजादिभ्यः धातुभ्यः यङ् उक्तः। तथा हि सूचि सूत्री मूत्री इति त्रयः चुरादौ पठिताः अकारान्ताः अनेकाचः। ततः अट रि अश ऊर्णुधातवः अजादिधातवः तेभ्यः यङ् अनेन विधीयते। वार्तिकेन यङ् प्रत्यये कृते सनाद्यन्ता धातवः इति सूत्रेण यङ् प्रत्ययान्तस्य धातुसंज्ञा भवति। इयमपि वृत्तिरेव एकार्थीभावमहिम्ना एव इमे अर्थविशेषाः बोध्यन्ते। अधुना यङ् प्रत्यये परे जायमानाः ये विशेषाः सन्ति ते सूच्यन्ते। तत्र संयङ्गोः इति सूत्रेण सन्नन्तस्य यङन्तस्य च द्वित्वं भवति बोभूयते इति उदाहरणम्। एवं गुणो यङ्लुकोः इति सूत्रेण अभ्यासस्य गुणः भवति यङि यङ्लुकि च बोभूयते इति रूपम्। दीर्घो अकितः इति अकितः अभ्यासस्य दीर्घः भवति यङि यङ्लुकि च। एवम् अटाट्यते इति रूपं तत्र भवति। यङि च अर्थेः इति सूत्रेण ऋधातोः गुणः भवति यङि यङ्लुकि च अरार्यते इति सूत्रम् इति उदाहरणं भवति। नुगतो अनुनासिकान्तस्य इति अनुनासिकान्तस्य अङ्गस्य योऽभ्यासः अदन्तः तस्य नुगागमः भवति यङि यङ्लुकि च इति बाभाम्यते इति तत्र उदाहरणम्। एवं चरफलोश्च चरफलोश्च इति सूत्रेण चरफल इति धातुद्वयस्य अभ्यासस्य नुगागमः भवति यङि यङ्लुकि च चञ्चूर्यते चञ्चूर्यते इति रूपं। तथा जपजभ दहदश भञ्जपशां च इति जपजभ इत्यादीनां धातूनाम् अभ्यासस्य नुग्भवति यङि यङ्लुकि च कृते जञ्जप्यते इति उदाहरणम्। उत्परस्यातः इति सूत्रेण चरफल इति धातुद्वयस्य यो अभ्यासः ततः परस्य अकारस्य उकारः भवति यङि यङ्लुकि च चञ्चूर्यते चञ्चूर्यते इति रूपम्। हन्तेर्हिंसायां यङि घ्निभावो वाच्यः इति वार्तिकेन हिंसार्थे हनधातोः घ्नि आदेशः भवति जेघ्नीयते जङ्घनीते इति रूपम्। अनन्तरं नीग्वञ्चु स्रंसु ध्वंसु भ्रंसु कसपदपद स्कन्दाम् इति वञ्चुस्रंसु इत्यादि धातूनाम् अभ्यासस्य नीगागमः भवति यङि यङ्लुकि च वनीवच्यते वरीवच्यते इत्यादि उदाहरणानि। रीगृदुब्धस्य च इति सूत्रेण ऋकारोपधस्य धातोः अभ्यासस्य रीगागमः भवति यङि यङ्लुकि च। ततः स्वपिस्यमि वेयां यङि स्वप् स्यं वे इत्यादि धातूनां सम्प्रसारणं भवति यङि। अनन्तरं ग्रो यङि इति सूत्रं गृधातोः रेफस्य लत्वं भवति यङ् प्रत्यये परे जेगिल्यते इति रूपम्। अनन्तरं चायः की इति सूत्रेण ची धातोः यङ् प्रत्यये परे की इति आदेशः विधीयते। ईघ्राद्मोः इति सूत्रेण घ्राध्वा धातोः ईकारः अन्तादेशः भवति यङ् प्रत्यये परे। अयं यि किङिति इति सूत्रेण शीङ् धातोः अयङ्गादेशः यादौ किङिति प्रत्यये विधीयते। अनया रीत्या यङ् प्रत्यये कृते ये विशेषाः धातौ जायन्ते ते सूचिताः। अधुना प्रक्रिया कथं भवति इति जानीमः। पुनः पुनः भवति इत्यर्थे भ्रशं भवति इत्यर्थे वा भूधातोः धातोरेकाचो हलादेः क्रिया समभिहारे यङ् इति सूत्रेण यङ् प्रत्यये कृते भूय इति स्थिते संयङ्गोः इति सूत्रेण यङन्तस्य द्वित्वे भूय भूय इति जाते अभ्याससंज्ञायां हलादिशेषः इति सूत्रेण अभ्यासस्य आदेः हलः शेषे भू भूय इति जाते गुणो यङ्लुकोः इति सूत्रेण अभ्यास उकारस्य गुणे योकारे भो भूय इति जाते अभ्यासे चर्चे इति सूत्रेण अभ्यास भकारस्य जष्ट्वे बकारे कृते बो भूय इति सनाद्यन्ता धातव इति सूत्रेण यङन्तस्य धातुसंज्ञायाम् अस्य ङित्वात् अनुदात्तं ङित आत्मनेपदमिति सूत्रेण आत्मनेपदसंज्ञायां वर्तमाने अर्थे वर्तमाने लट् इति सूत्रेण लट्लकारे अनुबन्धलोपे च कृते तिप्तस्जि इत्यादिना प्रथमपुरुषे एकवचने तप्रत्यये बो भूयत इति जाते टितात्मनेपदानां टेरे इति सूत्रेण एत्वे मध्ये शपि तस्य शप्रत्यये अतो गुणे इति पररूपे बो भूयते इति रूपम्। अधुना
पुनः पुनः अटति इत्यर्थे अटाट्यते इति रूपं भवति। तत्र पुनः पुनः अटति इत्यर्थे भ्रशम् अटति इत्यर्थे वा अटधातोः सूचिसूत्री मूत्री अट्यर्थे शूर्णोतिभ्यो यङ् इति वार्तिकेन यङ् प्रत्यये कृते अट् य इति स्थिते संयङ्गोः इति सूत्रेण यङन्तस्य द्वित्वे करणीये अजादेर्द्वितीयस्य इति सूत्रेण अजादेः धातोः द्वितीयस्य एकाचः द्वित्वम् इति नियमात् द्वितीयस्य एकाज्भागस्य द्वित्वे अट्य टु य इति जाते हलादिशेषः इति सूत्रेण अभ्यासस्य आदेः हल शेषे अट ट्य इति जाते दीर्घोकितः इति सूत्रेण अभ्यासस्य दीर्घे कृते अटाट्य इति जायते। ततः सनाद्यन्ता धातव इति सूत्रेण यङन्तस्य धातुसंज्ञायाम् अस्य ङित्वात् अनुदात्तङित आत्मनेपदमिति सूत्रेण आत्मनेपदसंज्ञायां वर्तमाने अर्थे वर्तमाने लट् इति सूत्रेण लट्लकारे अनुबन्धलोपे च कृते तिप्तझि इत्यादिना प्रथमपुरुष एकवचने तप्रत्यये अटाट्यत इति जाते कर्तरिषप् इति सूत्रेण शप्रत्यये टितात्मनेपदानां टेरे इति सूत्रेण टिभागस्य एकारादेशे अटाट्यते इति रूपं सिद्ध्यति। ततः पुनः पुनः अर्ति इत्यर्थे ऋधातोः सूचिसूत्री मूत्री अट्यत्यर्थी शूर्णोतिभ्यो यङ् वाच्यः इति वार्तिकेन यङ् प्रत्यये कृते धातोर्विहितत्वात् तस्य आर्धातुकसंज्ञायां सार्वधातुक आर्धातुकयोः इति सूत्रेण आर्धातुकप्रत्यये परे गुणे प्राप्ते प्रत्ययस्य ङित्वात् किङिति च इति सूत्रेण तन्निषेधे प्राप्ते तस्य बाधकं गुणविधायकं सूत्रं पठितं यङि च इति तेन यङ् प्रत्यये परे ऋधातोः संयोगादिधातोश्च गुणे कृते अर्य इति जाते संयङ्गोः इति सूत्रेण यङन्तस्य द्वित्वे करणीये अजादेः द्वितीयस्य इति सूत्रेण अजादेः धातोः द्वितीयस्य एकाचः द्वित्वम् इति नियमात् द्वितीयस्य एकाचः ऋय इति इत्यस्य द्वित्वे प्राप्ते नन्द्रासंयोगादयः इति सूत्रेण संयोगादिरेफः द्वित्वं न प्राप्नोति इति निषेधात् रेफरहितस्यैव द्वित्वे प्राप्ते धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रे भाष्यकारैः अरार्यते इति प्रयोगकरणात् यत्र संयोगः रेफयकारयोः भवति तत्र रेफस्य संयोगादेः द्वित्वनिषेधः न भवति इति ज्ञाप्यते। तेन रेफसहितस्यैव द्वित्वे कृते अर्यर्य इति जाते हलादिशेषः इति सूत्रेण अभ्यासस्य आदेः हलः शेषे अर्य इति जाते दीर्घोकित इति सूत्रेण अभ्यासस्य दीर्घे कृते अरार्य इति जाते सनाद्यन्ता धातवः इति सूत्रेण यङन्तस्य धातुसंज्ञायाम् अस्य ङित्वात् अनुदात्तङित आत्मनेपदमिति सूत्रेण आत्मनेपदसंज्ञायां वर्तमाने अर्थे वर्तमाने लट् इति सूत्रेण लट्लकारे अनुबन्धलोपे च कृते तिप्तझि इत्यादिना प्रथमपुरुषे एकवचने तप्रत्यये अरार्यत इति जाते कर्तरिषप् इति सूत्रेण शप्रत्यये टितात्मनेपदानां टेरे इति सूत्रेण टिभागस्य एकारादेशे अरार्यते इति रूपम्। गर्हितं चरति इत्यर्थे चरधातोः लुपसद चर जभ दह दशगृभ्यो भावगर्हायाम् इति सूत्रेण भावगर्हायाम् अर्थे यङ् प्रत्यये संयङ्गोः इति सूत्रेण यङन्तस्य द्वित्वे चर् चर्य इति स्थिते हलादिशेषे चचर्य इति जाते चरफलोश्च इति सूत्रेण चरधातोः अभ्यासस्य नुगागमे कित्वात् अन्तावयवे चन् चर्य इति जाते नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारे कृते स च पदान्तवद्वाच्यः इति वार्तिकात् नुगन्तस्य पदान्तवद्भावे वापदान्तस्य इति सूत्रेण विकल्पेन परसवर्णे चञ्चर्य इति जाते उत्परस्य अतः इति सूत्रेण धातोः अकारस्य उकारे कृते चञ्चुर्य इति जाते हलिच इति सूत्रेण उकारस्य दीर्घे चञ्चूर्य इति रूपं सनाद्यन्त धातवः इति सूत्रेण यङन्तस्य धातुसंज्ञायाम् अस्य ङित्वात् अनुदात्तङित आत्मनेपदमिति सूत्रेण आत्मनेपदसंज्ञायां वर्तमाने अर्थे वर्तमाने लट् इति सूत्रेण लकारे अनुबन्धलोपे च कृते तिप्तझि इत्यादिना प्रथमपुरुषे एकवचने तप्रत्यये चञ्चूर्यत इति जाते टितात्मनेपदानां टेरे इति सूत्रेण टिभागस्य एकारादेशे चञ्चूर्यते इति रूपं सिद्ध्यति। एवमेव वाव्रज्यते इति रूपं नित्यं कौटिल्ये गतौ इति सूत्रेण गतिकौटिल्ये अर्थे यङ् प्रत्ययः कुटिलं व्रजति इत्यर्थः। गृनिगरणे धातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये कृते ऋत इद्धातोः इति सूत्रेण ऋकारस्य इकारे रपदत्वे च कृते गिर्य इति स्थिते ग्रोयङि इति सूत्रेण धातोः रेफस्य लकारे धातोः द्वित्वे हलादिशेषे कुहोश्चु इति सूत्रेण अभ्यासगकारस्य जकारे गुणो यङ् लुकोः इति सूत्रेण अभ्यासस्य गुणे जेगिल्य इति यङन्तं रूपं ततः धातुसंज्ञायां तिबादीषु कार्येषु कृतेषु जेगिल्यते इति रूपं सिद्ध्यति। एवं स्मृ धातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये कृते यङि च इति सूत्रेण संयोगादेः धातोः गुणे कृते स्मर्य इति स्थिते द्वित्वे
स्मस्मर्य इति हलादिशेषे सस्मर्य इति जाते दीर्घोकितः इति सूत्रेण अभ्यास अकारस्य दीर्घे सास्मर्य इति जाते यङन्तस्य धातुसंज्ञायां तिबादिकार्येषु रूपमिदं सिद्ध्यति। एवं कुशब्दे इति धातोः क्रियासमभिहारे यङ् प्रत्यये द्वित्वे गुणे कुहोश्चु इति सूत्रेण अभ्यास ककारस्य चकारे प्राप्ते नकवतेर्यङि इति सूत्रेण चुत्वनिषेधे कृते अकृत् सार्वधातुकयो दीर्घः इति सूत्रेण धातोः उकारस्य दीर्घे को कूयते इति रूपं सिद्ध्यति। वञ्चधातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये द्वित्वे अभ्यासस्य नीग्वञ्चु स्रंसु ध्वंसु भ्रंसु कसपत पदस्कन्दाम् इति सूत्रेण नीगागमे वनि वञ्च इति स्थिते यङ् प्रत्ययस्य ङित्वात् अनिदितां हल उपदाया किङिति इति सूत्रेण धातुनकारस्य लोपे वनिवच्च इति जाते धातुसंज्ञायां तिबादिकार्येषु वनिवच्यते इति रूपम्। हनधातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये हन्तेर्हिंसायां यङि घ्नीभावो वाच्यः इति वार्तिकेन हिंसार्थे घ्नी आदेशे घ्नीय इति स्थिते द्वित्वे हलादिशेषे चुत्वे गुणे च जेघ्नीय इति जाते धातुसंज्ञायां तिबादिकार्येषु कृतेषु जेघ्नीयते इति रूपं सिद्ध्यति। हिंसाभिन्नार्थेषु तु हनधातोः अनुनासिकान्तत्वात् नुगतो अनुनासिकान्तस्य इति सूत्रेण नुगागमे अनुस्वारे परसवर्णे च कृते जङ्घन्यते इति रूपं सिद्ध्यति। एवं वृत् नृत् इति धातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये कृते संयङ्गोः इति सूत्रेण धातोः द्वित्वे कृते नृत् नृत् य इति स्थिते उरत् इति सूत्रेण अभ्यासरिकारस्य अत्वे रपरत्वे च हलादिशेषे रीगृदुब्धस्य च इति सूत्रेण रीगागमे कृते तस्य कित्वात् अन्तावयवे नरिनृत्यते वरिव्रत्यते इत्यादीनि रूपाणि तत्र भवन्ति। एवमेव प्रच्छधातोः रीगृदुब्धस्य च इति सूत्रेण रीगागमः न भवति ऋकारोपधत्वाभावात्, अतः वार्तिककारेण रीगृत्वतः इति वक्तव्यमिति वार्तिकमुक्तं तेन प्रच्छधातोरपि परिप्रच्छते इति रूपं सिद्ध्यति। स्वपधातोः यङ् प्रत्यये कृते धातोः स्वपि स्यमि वेयां यङि इति सूत्रेण संप्रसारणे सुप् इति जाते द्वित्वादिकार्येषु सोषुप्यते इति रूपं सिद्ध्यति। चायु पूजा निशामनयोः इति धातोः यङ् प्रत्यये चायः की इति सूत्रेण धातोः की आदेशे कृते द्वित्वे अभ्यासस्य गुणे चुत्वे च कृते चेकीयते इति रूपम्। ईघ्राद्मोः इति सूत्रेण घ्राधातोः ध्माधातोश्च यङ् प्रत्यये कृते आकारस्य ईत्वं भवति, तेन जेघ्रीयते देध्मीयते इत्यादीनि रूपाणि सिद्ध्यन्ति। शीङ् धातोः यङ् प्रत्यये कृते अयङ् यी किङिति इति सूत्रेण यकारादौ किङिति प्रत्यये परे अयङ् आदेशः भवति, ततः द्वित्वादौ कृते शासय्यते इति रूपं सिद्ध्यति। अत्र सर्वत्रापि आर्धधातुकप्रत्ययेषु तासादिषु परेषु यस्य हलः इति सूत्रेण यकारलोपः अतोलोपः इति सूत्रेण अकारलोपश्च भवति इति विशेषः। बोभविता बेभिदिता इत्याद्युदाहरणानि। एतावता यङ् विशेषाः उक्ताः, अतः परं यङ् लुगन्त विशेषाः कथ्यन्ते। तत्र यङ् लुक् यदा विधीयते तदानीं यङ्गोचि च इति सूत्रेण यङ् प्रत्ययस्य लुक् भवति, अच् प्रत्यये परे तदभावे च बहुलं लुक् भवति इत्यर्थः। तेन यङ् लुकः अनैमित्तिकत्वं सिद्ध्यति। यङ् प्रत्ययस्य लुक् वर्तते, अतः अनुदात्तं यदा आत्मनेपदमिति सूत्रेण आत्मनेपदं न भवति, परस्मैपदमेव भवति इति विशेषः। शब्विकरणप्रत्ययः भवति, शन् इत्यादि विकरणप्रत्ययाः न भवन्ति। तत्तद्गणेष्वेव तेषां पाठात्। चर्करीतं च इति अदादिगणपाठे पठितत्वात् यङ् लुगन्तानाम् अदादिगणे अन्तर्भावः वर्तते, तेन अधिप्रप्रतिभ्य शपः इति सूत्रेण शप् प्रत्ययस्य लुक् भवति। अत्र केचन कार्यविशेषाः, यथा यङ्गो वा इति सूत्रेण यङन्तात् परस्य हलादेः पितः सार्वधातुकस्य इडागमः विकल्पेन भवति, बोभवीति बोभोति इति। अत्र प्रक्रिया तु इत्थं वर्तते। भूधातोः पोनः पुण्ये इत्यस्मिन् अर्थे वृषार्थे वा यङ् प्रत्यये कृते भूय इति जाते द्वित्वे अभ्यासकार्येषु बोभूय इति जाते यङ्गोचि च इति सूत्रेण यङ् प्रत्ययस्य लुकि बोभू इति जाते सनाद्यन्तत्वात् धातुसंज्ञायां लट्लकारे प्रथमपुरुषे एकवचने तिप्रत्यये तस्य सार्वधातुकत्वात् पित्वाच्च अनेन सूत्रेण ईडागमे कृते बोभू इति स्थिते सार्वधातुकार्धधातुकयोरिति सूत्रेण गुणे अवादेशे च कृते बोभवीति बोभोति रूपम् इडागमाभावे तु इति रूपद्वयं सिद्ध्यति। एवमेव पास्पर्धीति बेभिदिति इत्यादि रूपाणि अपि तत्र भवन्ति। एवं ऋग्रिकौ च लुकि इति तत्र ऋकारोपदस्य धातोः अभ्यासस्य
रुक् रिक् रीक् इति एते आगमाः भवन्ति यङ्लुकि इत्यर्थः। उदाहरणं नृत् धातोः क्रियासमभिहारे अर्थे यङ् प्रत्यये कृते द्वित्वे ननर्त य इति जाते यङ्गोचिसूत्रेण यङ् प्रत्ययस्य लुकि अभ्यासस्य प्रकृतसूत्रेण ऋगागमे नर नर्त इति, ऋगागमे नरीनर्त इति, रीगागमे नरीनर्त इति यङ्लुङन्तः धातुः भवति। ततः लटि तिप्रत्यये ईडागमपक्षे नर्नर्तीति नरीनर्तीति नरीनर्तीति इति रूपाणि, ईडागमाभावपक्षे तु नर्नर्ति नरीनर्ति नरीनर्ति इति च रूपाणि भवन्ति। एवमेव व्रतधातोः ईडागमपक्षे वर्वर्तीति वरीवर्तीति वरीवृतीति तदभावे वर्वर्ति वरिवर्ति वरीवर्ति इति रूपाणि। ऋतश्च इति अन्यदेकं सूत्रं। ऋकारान्तस्य धातोः अभ्यासस्य रुक् रिक् रीक् एते आगमाः भवन्ति यङ्लुकि। उदाहरणार्थं चर्करीति चरीकरीति चरीकरीति इति रूपम्। ईडागमभावपक्षे तु चर्कर्ति चरिकर्ति चरीकर्ति इति रूपाणि। एवमेव तृ कृ इत्यादि धातूनामपि व्यवस्था भवति। एवमेव अयं यङ्लुङन्तधातूनां संक्षिप्तः परिचयः भवतां जातः। अत्र सर्वत्रापि हलादिपिति सार्वधातुके ईडागमः विकल्पेन उक्तः, अतः रूपद्वयं भवति। ऋकारोपधे ऋकारान्ते च रुक् रिक् रीक् इति आगमत्रयविधानात् तत्र तु षड्रूपाणि भवन्ति। यथा बोभवीति बोभोति बोभोतः बोभूवति बोभवीसि बोभोसि बोभोतः बोभोतः इति, बोभवीमि बोभोमि बोभोवः बोभोमः इत्यादि रूपाणि। ऋकारान्तानां ऋकारोपधानाञ्च एकवचने रूपाणि प्रायः षड् भवन्ति। तद्यथा चर्करीति चर्कर्ति चरिकरीति चरिकर्ति चरीकरीति चरीकर्ति इति। एतावता यङ्लुक् विषयेपि भवद्भिः ज्ञातम्। अतः परं नामधातुप्रकरणविशेषाः अधुना सूच्यन्ते। तत्र नामधातुः इत्यस्य कः अर्थः इत्युक्ते, नामधातुः इत्यत्र नामपदघटितः धातुः इत्यर्थः। नाम इत्यनेन सुबन्तं तद्रहितं वा प्रातिपदिकम् इति वा गृह्यते। तत्र सन् क्यच् काम्यच् क्यङ् क्यश् क्विप् निच् निङ् यङ् यक् आय् इयङ् निङ् एते प्रत्ययाः पाणिनिना विहिताः। तेषां सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा उक्ता। एतेषु केचित् प्रत्ययाः शुद्धप्रातिपदिकेभ्यः केचित् सुबन्तेभ्यः जायन्ते इति विशेषः। एतत् प्रत्ययसंयोगात् नाम्नामपि धातुत्वं सिद्ध्यति इति एतेषां नामधातुरिति व्यवहारः। क्यजादयः प्रत्ययाः सुबन्तप्रातिपदिकादिभिः मिलित्वा विशिष्टम् अन्यमर्थं च बोधयन्ति, तेषां वृत्तिव्यवहारः। सन् प्रत्ययस्य तत्सहचरितत्वात् वृत्तिता इति ज्ञेयम्। अधुना तत्र नामधातुप्रकरणे क्यच् प्रत्ययः कश्चन भवति, तद्विषये प्रस्तावः क्रियते। सुपः आत्मनः क्यच् इति सूत्रम्। अस्मिन् सूत्रे धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रात् कर्मणः इच्छायां वा इत्यनुवर्तते। अयमपि पदविधिरेव, अतः समर्थपदविधि इति परिभाषायाः उपस्थितिरत्र भवति। इच्छाकर्मभूतात् सुबन्तात् समर्थात् इच्छार्थे क्यज् भवति इति। उदाहरणं पुत्रम् आत्मनः इच्छति इत्यर्थे पुत्र य इति अलौकिकविग्रहवाक्ये अत्र सामर्थ्यात् सनाद्यन्तः धातवः इति सूत्रेण धातुसंज्ञा, सुबोधातुप्रातिपदिकयोः इति सूत्रेण धात्वयवस्य सुपः लुकि पुत्र य इति स्थिते क्यचिच इति सूत्रेण क्यच् प्रत्यये परे पूर्वस्य अकारस्य ईकारे कृते पुत्रीय इति क्यजन्तः धातुः। तस्मात् लट्लकारे प्रथमपुरुष एकवचने तिप्रत्यये कर्तरि शप् इति सूत्रेण शप् विकरणप्रत्यये पुत्रीय अति इति स्थिते अतो गुणे इति सूत्रेण पररूपे पुत्रीयति इति रूपं सिद्ध्यति। अयं क्यजन्तः धातुः धात्वर्थसंगृहीतः इति कृत्वा अकर्मक एव। अतः परं सूत्रं वर्तते उपमानादाचारे। उपमानबोधकात् कर्मवाचकात् सुबन्तात् समर्थात् आचारार्थे क्यज् भवति इति। अयमपि क्यज्विधायक एव। तत्र पुत्रमिव आचरति पुत्रीयति इति प्रक्रिया तो पूर्ववदेव, किन्तु अत्र विशेषः पुत्रीयति छात्रं चैत्रः इति। अत्र कर्मद्वयं वर्तते, पुत्रः छात्रश्च इति। पुत्ररूपस्य कर्मणः धात्वर्थ संगृहीतत्वेपि छात्ररूपकर्मणः संगृहीतत्वाभावात् अयं धातुः सकर्मकः भवति। तेन आचारार्थे विहितः क्यच् सकर्मकः इति ज्ञायते। अनन्तरं नमो वरीवश्चित्रङ्गः क्यच् इति सूत्रेण नमः वरीव चित्र इति शब्देभ्यः करणे अर्थे क्यच् प्रत्ययः विधीयते।
उदाहरणं भवति नमस्यति, वरिवस्यति, चित्रीयति इति तत्र रूपाणि सिद्ध्यन्ति। काम्यच् अयं प्रत्ययः पूर्वोक्तार्थे एव भवति। काम्यच्च इच्छाक्यजर्थे क्याम्यज् भवति इति। यथा पुत्रकाम्यति, यशस्काम्यति, सर्पिष्काम्यति इत्यादीनि उदाहरणानि। क्यङ् प्रत्ययस्तु कर्तुः क्यङ् सलोपश्च इति। उपमानवाचकात् कर्तृबोधकात् आचारार्थे क्यङ् प्रत्ययः विधीयते। कर्तृवाचकं सकारान्तं चेत् अन्त्यस्य सकारस्य लोपः भवति इति विशेषः। सनाद्यन्ता धातवः इति सूत्रेण धातुत्वं ञित्वाद् आत्मनेपदं विद्वान् इव आचरति विद्वायते, कृष्ण इव आचरति कृष्णायते इत्यादीनि उदाहरणानि। ततः सूत्रं भवति शब्दवैर कलहाभ्रकण्वमेघेभ्यकरणे इति। शब्द वैर कलह अभ्र कण्व मेघ शब्दाः करोत्यर्थे कर्मभूताः भवन्ति, तदा कङ् प्रत्ययः भवति। उदाहरणं शब्दं करोति इत्युक्ते शब्दायते इति उदाहरणं। क्यश् प्रत्ययः लोहितादि डाज्भ्यः क्यश् इति सूत्रेण लोहितादि शब्देभ्यः डाजन्तेभ्यः भवति इत्यर्थे अभूत तद्भावे च क्यश् प्रत्ययः भवति। अलोहितः लोहितो भवति इत्यर्थे लोहित शब्दात् क्यश् प्रत्यये धातु संज्ञानां वा क्यशः इति सूत्रेण विकल्पेन परस्मैपद संज्ञायां लोहितायति लोहितायते इति रूपद्वयं सिद्ध्यति। एवं क्युक् प्रत्ययोपि विधीयते। सर्वप्रातिपदिकेभ्यः आचारे क्युः वा वक्तव्यम् इति तत्र वार्तिकं। तेन सर्वप्रातिपदिकेभ्यः आचरति इत्यर्थे क्विप् प्रत्ययः साध्यते। आचारक्विबिति तस्य व्यवहारः। कृष्ण इव आचरति इत्यर्थे कृष्णशब्दात् क्विप् प्रत्यये सर्वस्यापि लोपे कृष्ण इति सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञा प्राप्नोति। ततः लट्लकारे कृष्णति इति रूपम्। एवं सति प्रयोगे एतादृशानां रूपाणां निष्पत्तिः इति ज्ञातव्यं। ततः णिच् प्रत्ययः कश्चन विहितः। मुण्ड मिश्र श्लक्ष्ण लवण व्रत वस्त्र इत्यादि सूत्रेण तत्र णिच् प्रत्ययः विहितः। अनेन सूत्रेण तावत् मुण्ड मिश्र श्लक्ष्ण लवण व्रत वस्त्र हल कल तूस्त प्रातिपदिकेभ्यः करोत्यर्थे कर्मणि विद्यमानेभ्यः णिच् प्रत्ययः विधीयते। उदाहरणं मुण्डं करोति मुण्डयति, मिश्रं करोति मिश्रयति इत्यादि रूपाणि। अनन्तरं णिङ् प्रत्ययः कश्चन वर्तते। पुच्छभाण्ड चीवराण्णिङ् इति सूत्रेण पुच्छभाण्ड चीवर शब्देभ्यः णिङ् प्रत्ययः भवति। यथा उत्पुच्छयते विविधं विरुद्धं वा पुच्छम् उत्क्षिपति इत्यर्थः। अनया रीत्या संग्रहेण नामधातु प्रकरणस्य परिचयः भवतां जातः। इत्येतावता अस्मिन् पाठे भवतां कृते यद्यदध्यापितं तस्य बिन्दुरूपेण साररूपेण वा पुनः संक्षेपेण कथनं मया अत्र क्रियते तेन विषयस्य भवतां दृढीकरणं भविष्यति श्रुतस्य सर्वस्यापि। अत्र पाठ्यांशस्य नाम आसीत् अस्माकं यङ् यङ् लुक् नामधातु प्रकरणम् इति। तत्र यङ् इति धातोरेकाचो हलादे क्रियासमभिहारे यङ् इति सूत्रेण क्रियासमभिहारे यङ् प्रत्ययः विधीयते। क्रियासमभिहारो नाम पुनः पौनः पुण्येन भृशार्थो वा इति द्योत्यते। एवञ्च आदौ तावत् अस्माभिः यङ् प्रत्यये विषये ज्ञातं। तत्र यथा पुनः पुनः भृशं नृत्यति नरी नृत्यते इत्यादि रीत्या पुनः पुनः भृशार्थे भवति इत्युक्ते बोभूयते इत्यादि रूपाणि तत्र साधितानि। एवं यङ् प्रत्यये ये विशेषाः आसन् तत्र संयङ्गोः इत्यनेन द्वित्वं भवति। द्वित्वानन्तरम् अभ्यासादि कार्याणि यथावत् प्रवर्तन्ते तानि सर्वाण्यपि सूचितानि। अनन्तरं मध्ये केचन विशेषाः ये यङ् प्रत्यये कृते जायन्ते धातोः ते सर्वेपि क्रमेण सूचिताः। ततः परं यङ् लुक् विषये अस्माभिः ज्ञानं प्राप्तं। यङ् लुक् इत्युक्ते तत्र निमित्तं किमपि न भवति। कुतः इत्युक्ते यङ्गोचि च इति सूत्रेण अजादि प्रत्यये परे यङ्गः लुक् भवति इत्युक्त्वा बहुलग्रहणात् पुनः अनिमित्तकत्वमपि तत्र साधितं। तेन अनिमित्तकत्वेपि नाम निमित्तं नास्ति तदानीमपि यङ् लुक् भविष्यति इति कारणात् यदा यङ् लुक् भवति तदानीं तु ञित्वाभावात् अनुदात्तञ्ञित आत्मनेपदमिति सूत्रेण तत्र आत्मनेपदं न विधीयते। अतः तत्र परस्मैपदमेव भवति। तेन बो भवति बो भवति इत्यादि रूपाणि तत्र सिद्ध्यन्ति। एवञ्च यङ् प्रत्ययो यथा विहितः तेनैव सूत्रेण यङं विधाय ततः यङ्गोचि च इति सूत्रेण तावत् यङ् प्रत्ययस्य लुग् विधीयते। यङ् प्रत्ययस्य लुकं विधाय ततः यस्य हल इति सङ्घातस्य अयमेकः पक्षः वर्तते। तत्र यकारमात्रस्य लोपः वा यकार अकारसहितस्य सङ्घातस्य लोपो वा इति तत्सर्वमुक्त्वा यदा
भूधातोः भ्रजार्थे यङ् प्रत्ययः विहितः, ततः बोभूय इति जाते यकारस्य लोपः, ततः बोभू इत्यस्य तावदस्माभिः धातुसंज्ञा विहिता सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञां विधाय पुनः ततः लडादिकार्याणि कृतानि, तेन बो भोति बो भविति इत्यादीनि रूपाणि सिद्ध्यन्ति। अवान्तरकार्याणि च तत्र वर्तन्ते, तानि अपि क्रमेण प्रतिपादितानि। ततः परं नामधातुविषये अस्माभिः पठितं। नामधातुः इत्युक्ते कथं तत्र नामधातुः इत्युक्ते नाम इत्यनेन प्रातिपदिकं वा गृह्यते इति। एवञ्च तत्र सन् क्यच् काम्यच् इत्यादि ये प्रत्ययाः उक्ताः, तत्र क्यच् काम्यच् क्यश् क्यङ् क्विप् एते प्रत्ययाः प्रातिपदिकेभ्यः उक्ताः। तत्र पुनः सनाद्यन्ता धातवः इति सूत्रेण तत्र धातुसंज्ञा विधीयते। एवञ्च नामपदघटितः यः धातुः सः नामधातुः इति व्यवहारः। तेन पुत्रम् आत्मनः इच्छति इत्यर्थे पुत्रीयति इति रूपं सिद्ध्यति। तत्र क्यच् प्रत्ययः सुपः आत्मनः क्यच् इति सूत्रेण विधीयते। एवमेव काम्यच् इति प्रत्ययोऽपि तस्मिन्नेव अर्थे विधीयते। अनन्तरं क्यश् प्रत्ययः लोहितादिभ्यः डाजेभ्यः क्यश् इति लोहितायते लोहितायति इत्यादीनि रूपाणि तत्र। अनया रीत्या नामधातुप्रकरणे बहवः विशेषाः आसन्। पुनः तत्र क्विप् प्रत्ययविषयेपि उक्तं। सर्वप्रातिपदिकेभ्यः क्विब् वा वाच्य इति वार्तिकेन सर्वेभ्यः प्रातिपदिकेभ्यः क्विब् भवति, स च सर्वापहारी लोपः भवति तस्य इति कृत्वा सर्वमपि लुप्यते इति कारणात् यथा कृष्ण इव आचरति इत्यर्थे यदा कृष्णशब्दात् विधीयमानस्य क्विपः सर्वात्मना लोपः भवति तर्हि कृष्ण इत्येव अवशिष्यते। ततः पुनः लडादिकार्यं विधाय कृष्णति इति रूपम्। अनया रीत्या तत्र ये विशेषाः आसन् ते सर्वेपि विशेषाः नामधातुविषयेपि उक्ताः। एतावता भवतां कृते यद्यदध्यापितमासीत् तस्य सारोऽपि कथितः। एवञ्च पाठ्यांशे अस्मिन् भवद्भिः यङ् विषये यङ् लुक् विषये नामधातुविषये च ये विशेषाः आसन् तेषां विषये सम्यक्तया ज्ञातम् इति शुभमस्तु। धन्यवादः।